नमस्ते देवि गायत्री सावित्रि त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्रिके मले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्डव्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानि नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षात् रुद्रस्त्वम् इन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनौ भगः। पूषार्यमा मरुत्वांश्च ऋषयोऽपि मुनीश्वराः पितरो नागा यक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुस्सामविद्याश्च यथर्वाङ्गिरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः।